चलति। मुनित्रयम् इत्यत्र मुनिपदार्थस्य एवञ्च त्रयमिति पदार्थस्य परस्परान्वयित्वं रूपसामर्थ्यं वर्तते। परस्परान्वयित्वं रूपसामर्थ्यं परस्परान्वयित्व रूप सामर्थ्यं वर्तते। परस्परान्वयित्वरूपसामर्थ्यं वर्तते। अतः अत्र षष्ठी समासः वर्तते षष्ठी इति सूत्रेण इति श्रीमद्भिः प्रतिपादनं वर्तते। अत्र उच्यते यत् अत्र समासः दुर्लभः एव यतोहि तत् विशेषितं सूत्रं वर्तते पूरणगुणसहितार्थसदव्यक्तव्यसमानाधिकरणेन। सूत्रार्थः वर्तते पूर्णाद्यर्थैः सदादिविश्च षष्ठी न समस्यते। यथा काकस्य काष्णमित्यत्र काष्णम् इति गुणवाचकं सुबन्तं तेन साकं काकस्य इति षष्ठ्यन्तसुबन्तस्य समासः न भवति। तद्वदेव अत्रापि त्रयमिति पदं तित्वसङ्ख्यायावाचकं संख्या च गुणः एव। अतः त्रयमित्यस्य गुणवाचकत्वात् अनेन साकं मुनीनामिति षष्ठ्यन्तसुबन्तस्य समासः नैव भविष्यति। कथं श्रीमद्भिः अत्र षष्ठी समासः प्रतिपादितः इति अस्माकं प्रश्नः। श्रीमद्भिः मुनित्रयमित्यत्र षष्ठी समासस्य दुर्लभत्वं प्रतिपादितं। पूरणगुणसहितार्थसदव्यक्तव्यसमानाधिकरणेन इत्यनेन शास्त्रेण अत्र षष्ठी समासस्य निषेधः भविष्यति इति तेषाम् आशयः। तत्र उच्यते अस्य सूत्रस्य अर्थः यः अस्ति यत् पूर्णाद्यर्थैः सदादिविश्चषष्ठी न समस्यते। तत्र गुणवाचकः शब्दः तादृशः एव ग्रहीतव्यः यः मात्रगुणवाचकः। नाम गुणमात्रवाचकेन सह समर्थेन सुबन्तेन सह षष्ठी न समस्यते इति अस्य सूत्रस्य अर्थः अस्ति। अत्र त्रयम् इत्यस्य यः अर्थः सः तु त्रित्वसङ्ख्याविशिष्ट अवयवघटितसमुदायः अस्ति। अत्र गुणः मात्र अर्थः नास्ति इति तु प्रकारतया अस्ति। अतः अत्र अस्य सूत्रस्य प्रवृत्तिर्न भविष्यति। अतः अत्र समासस्य निषेधः नैव भविष्यति। अतः अत्र समासः भविष्यति। एवं च समाधानान्तरमपि अत्र अस्ति यद् अनित्योऽयं गुणेन निषेधः तदशिष्यं संज्ञाप्रमाणत्वात् इति निर्देशात्। अतः अत्र समासस्य अनित्यता अपि अस्ति। अतः समासनिषेधस्य शास्त्रस्य अनित्यता अपि अस्ति। अतः समासः भविष्यति। अतः समासे दुर्लभत्वं नास्ति। अतः मुनीनां मुनित्रयमिति षष्ठी समासः अत्र भवति। महोदयेन मुनित्रयम् इत्यस्य विचारः कृतः यत् मुनित्रयम् इत्यत्र षष्ठी समासः भविष्यति। इदानीं मुनित्रयम् इत्यत्र द्वितीया वर्तते। तर्हि मङ्गलाचरणं वर्तते मुनित्रयम् इत्यत्र इति परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं गच्छति। मुनित्रयम् इत्यत्र द्वितीया विहिता। केन सूत्रेण द्वितीया आगता? तर्हि सूत्रं वर्तते कर्मणि द्वितीया इति। तेन सूत्रेण द्वितीया तदैव विधीयते यदा तत्र अनुक्तकर्म भवति। तस्य सूत्रस्य अर्थो भवति अनुक्ते कर्मणि द्वितीया स्यात्। तर्हि मुनित्रयम् इत्यत्र किं निरूपितकर्मत्वं वर्तते? नाम अस्य कर्मसंज्ञा केन सूत्रेण विहिता? कथं भवति कर्मसंज्ञा? कथं च अत्र द्वितीया भवति एतस्य प्रश्नः। आओ थोड़ा पास में आ जाओ, तुम भी आ जाओ यार, थोड़ा बढ़ जाइए, क्या दिक्कत है? कोरोना नहीं है, कोरोना गतम। तत्र कर्मणि द्वितीया इत्यनेन शास्त्रेण अत्र द्वितीया विभक्ति भवति। कर्मणि द्वितीया कर्तुरीप्सितमं कर्म इति सूत्रस्य अर्थः भवति अनेन कर्म संज्ञा भवति। अनेन कर्मसंज्ञा भवति। तदनन्तरं कर्मणि द्वितीया इत्यनेन शास्त्रेण द्वितीया विभक्ति भवति। कर्तुरीप्सितमं कर्म इति शास्त्रस्य सूत्रस्य अर्थः कस्य कर्म संज्ञा भवति? मुनित्रयम् इत्यस्य कर्मसंज्ञा भवति। कस्य भवति? कर्म संज्ञा कस्य भवति? मुनित्रयम् पदार्थस्य। पदार्थस्य। हाँ, मुनित्रय इति पदार्थस्य। मुनित्रयम् इत्यस्य। तर्हि सूत्रस्य अर्थः वर्तते प्रकृतधात्वर्थव्यापारप्रयुज्य प्रकृतधात्वर्थफलाश्रयत्वेन इच्छिद्देश्य कारकं कर्मसंज्ञं स्यात्। इच्छिद्देश्यताश्रयं कारकं कर्मसंज्ञं स्यात्। समन्वय प्रकार
प्रकृत धातुः नव उपपदपूर्वक क्री धातुः प्रकृत धातुपात व्यापारः प्रीत्यनुकूल व्यापारः प्रकृत धात्वर्थ व्यापार प्रयोज्य प्रकृत धात्वर्थ फलं प्रीतिः तदाश्रयः मुनित्रयमिति तस्य तदाश्रयं मुनित्रयम् प्रकृत धात्वर्थ व्यापार प्रयोज्य प्रकृत धात्वर्थ फलाश्रयत्वेन इच्छा अयं एति मुनयः मदवृत्ति व्यापार प्रयोज्य प्रकृत मदवृत्ति व्यापार प्रयोज्य फलाश्रयत्वान् भवतु इत्याकारक इच्छा फलाश्रया भवन्तु ऐसे फलाश्रयाः भवन्ति इत्याकारकारिका इच्छा एवं तस्य उद्देश्यं तस्याः उद्देश्यताश्रयः मुनित्रयः एवञ्च तस्य कर्मसंज्ञा भवति तदनन्तरम् अत्र कर्मणि द्वितीय इत्यनेन शास्त्रेण द्वितीया विभक्तिः भवति अनुक्तकर्मणः सत्यात् अत्र द्वितीया विभक्तिः भवति अतः मुनित्रयम् इत्यत्र द्वितीया विभक्तिः सिद्धा इति अनेन प्रतिपादितम् अत्र श्रीमद्वे उक्तं यत् अत्र मुनित्रय इत्यस्य कर्तरीक्षितमम् अनेन सूत्रेण कर्मसंज्ञा भवति एवञ्च तं कर्मसंज्ञाम् आश्रित्य कर्मणि द्वितीयानेन सूत्रेण तां कर्मसंज्ञाम् आश्रित्य अत्र कर्मणि द्वितीयानेन सूत्रेण द्वितीया भवति कर्तरीक्षितमं कर्म इत्यर्थः वर्तते प्रकृतधातुपात्रप्रधाने भूतव्यापार प्रयोगधात्वर्थ फलाश्रयत्वेन इच्छयोद्देश्यं कारकं कर्मसंज्ञा स्यात् प्रकृतधातु नमः उपत्पूर्वक्रिय धातु प्रकृतधात्वर्थप्रधाने भूतव्यापारः प्रत्यनुकूलव्यापारः सव्यापारः कीदृशः प्रीत्यनुकूलः यः व्यापारः वर्तते स कीदृशः वर्तते तस्य स्वरूपं किमस्ति अरे करशिर संयोगादिरूपः क्या नमस्कारादिरूपः प्रणाम इत्यादि शब्दोच्चारण रूपः हाँ प्रकृतात्वर्थ फलम है प्रकृतात्वर्थ इच्छा व्यापारजन्य फलाश्रयाः भवन्तु इच्छयोद्देश्यं कारकं मुनित्वेति अतः तस्य कर्मसंज्ञा भवति एवञ्च तां कर्मसंज्ञाम् आश्रित्य तत् कर्म द्वितीयानेन सूत्रेण द्वितीया भवति इति श्रीमद्विरुक्तं तर्हि अत्र कर्म द्वितीयानेन सूत्रेण द्वितीया भवति किन्तु अत्र एकं सूत्रमस्ति नमः स्वस्ति स्वाहा सदा अलम्बसयोगाच्च अस्य अर्थः वर्तते नमः इत्याद्यन्तं पदस्य सहोच्चारणे सति चतुर्थी भक्तिः भवति तर्हि अत्र नमः इति शब्दस्य सहोच्चारणं वर्तते तर्हि अत्र द्वितीया भवति किन्तु अत्र नमः स्वस्ति स्वाहा सदा अलम्बसयोगाच्च अनेन सूत्रेण चतुर्थी अपि प्राप्ता भवति तर्हि अत्र कथं द्वितीया कृता भवद्भिः अत्र चतुर्थी भक्तिः कथं न भवति इति भवद्भिः उक्तं तत्र नमस्वस्ति स्वाहा सदा स्वधा अलम्बसद्योगाच्च इत्यनेन नमत्पदस्य योगे चतुर्थी विभक्ति प्राप्ता वर्तते तर्हि कथम् अत्र चतुर्थी विभक्ति न इति भवद्भिः भवद्भिः पृष्टम् तर्हि अत्र उच्यते अत्र चतुर्थी विभक्तिः वर्तते उपपदविभक्तिः अतः एकः नियमः वर्तते उपपदविभक्तेः कारकविभक्तिर्बलीयसी इत्यनेन तत्र कारकविभक्तेः बलीयस्त्वात् कारकविभक्तिः उपपदविभक्ति विहाय तत्र कारकविभक्ति द्वितीया विभक्तिः एव भवति कारकविभक्ति लक्षणं किम् उपपदविभक्तेः लक्षणं किं सर्वं समन्वयपूर्वकं वदतु कारकविभक्तेः लक्षणं वर्तते नाम कारकविभक्तेः लक्षणं वर्तते तत्र क्रियाकारकभावसम्बन्ध आश्रित्य जायमाना विभक्तिः कारकविभक्तिः क्रियाकारकभावसम्बन्ध आश्रित्य अरे संबंधवाचिका विभक्ति कारक विभक्ति संबंधवाचिका विभक्तिः कारकविभक्तिः अपि च उपपद क्रियाकारक संबंध क्रियाकारका भाव अरे क्रियाकारक भाव
क्रियाकारक भाव संबंधेतर संबंध वाचिका विभक्ति उपपद विभक्ति। अतः अत्र तत्र द्वितीया विभक्ति क्रियाकारक भाव संबंधम आश्रित जायमान विभक्ति वर्तते। अभी तो नमः शब्दस्य योगे यह चतुर्थी विभक्ति प्राप्त सा विभक्ति क्रियाकारक भाव संबंधेतर संबंध वाचिका विभक्ति वर्तते। कथम? यतो हि अत्र द्वितीया विभक्ति इत्यत्र नमस्कृत्य इति क्रियायाः क्रियानिरूपित फलाश्रयत्वेन तद् मुनित्रय इत्यस्य द्वितीया विभक्ति त्रय इत्यत्र द्वितीया विभक्ति प्राप्ता वर्तते। द्वितीया विभक्ति कारक विभक्ति कथम? क्रियाकारक संबंध प्रतिपादिका कथम? चतुर्थी व्यक्ति उपद व्यक्ति नमस्कृत्य इति क्रिया वर्तते। अतः नमस्कार रूपया क्रिया नमस्कार रूपया क्रिया करसंयोग रूपया क्रिया तस्य फलाश्रयत्वेन तत्र कः सम्बन्धः वर्तते? यस्याः वाचिका द्वितीया विभक्ति तत्र सम्बन्धः अस्ति। कः सम्बन्धः? क्रिया निरूपित फलाश्रयत्व। एतत्तु क्रियाकारक भाव तत्र कारकं किमस्ति? कथं? कहे अस्तु अग्रे महोदय हैं? बोलिए, अच्छे से बोले नहीं। श्रीवद्यत् प्रतिपादितं। हाँ हाँ श्रीवद्यत् प्रतिपादितं द्वितीय कथम मुनित्रयम् इत्यत्र द्वितीय विभक्ति भवति नमा योगे चतुर्थी विभक्ति एव स्यात्। चतुर्थी व्यक्ति अपि प्राप्ता वर्तते, कथं न भवति? कथं न भवति? अतः अस्य उत्तरं भवति क्रिया कार्य उपपद विभक्तिं प्रति कार्य विभक्ति बनी उपपद विभक्ति है कार्य विभक्ति बनी। ऐसे काम नहीं चलेगा। देखिए क्या ऐसे काम चलेगा क्या? मुनित्रयम् इत्यत्र कथं न नमस्ते स्वाहा अलम्बषणयोगात् चैतन्येन सूत्रेण चतुर्थी कथम् अत्र द्वितीया इति आशङ्कितम्। अत्रोच्यते मया अत्र कर्मणि द्वितीया इत्यनेन विहिता या द्वितीया वर्तते सा क्रिया नाम कार्यविभक्ति वर्तते। एवञ्च नमस्ते स्वाहा अलम्बषणयोगात् इत्यनेन प्राप्ता या चतुर्थी विभक्ति सा उपनिविभक्ति वर्तते। एवञ्च उपनिविभक्तेः कारकविभक्ति बलियसि इति नियमात् उपनिविभक्तिं चतुर्थीं बाधयित्वा कारकविभक्ते एव तत्र कारकविभक्तीनां द्वितीयायाः एव तत्र प्रसक्तिः भवति। नाम तत्र द्वितीया एव भवति तर्हि मुनित्रयमिति सिद्ध्यति। अत्र किम् अत्र उपनिविभक्तेः किं लक्षणं वर्तते एवञ्च कारकविभक्तेः किं लक्षणं वर्तते इति चेत् या क्रियाकारकभावसम्बन्धप्रतिपादिका विभक्ति सा कारकविभक्ति एवञ्च या विभक्ति क्रियाकारक भावेतर संबंधेतर संबंध प्रतिपादिका विभक्ति वर्तते सा उपनिविभक्ति। यथा अत्र या द्वितीया वर्तते सा कर्मणि आगता, अतः तया कर्मत्वं प्रतिपाद्यते। कर्मत्वं च किमपि क्रियानिरूपकं भवत्येव, अतः अनया द्वितीयया क्रियाकर्मत्वरूप क्रियाकारकभाव संबंधः प्रतिपाद्यते। अतः इयं द्वितीया विभक्ति क्रियाकारकभाव संबंध प्रतिपादिका वर्तते, अतः कार्यविभक्ति। एवञ्च या चतुर्थी विभक्ति वर्तते जहाँ या नमस्ते स्वाहा लम्बषणयोगात् सूत्रेण प्राप्ता या चतुर्थी वर्तते सा एवं विभक्ति नास्ति। नाम क्रियाकारकभाव संबंध प्रतिपादिका नास्ति, अपितु क्रियाकारकभाव संबंधेतर संबंधः नाम उद्देश्य विधेय भावरूप संबंध प्रतिपादिका वर्तते। अतः अस्याः उपनिविभक्तित्वं सिद्धम्। एवञ्च तस्याः द्वितीयायाः विभक्तेः कारकविभक्तित्वं सिद्धम्। अतः उपनिविभक्ते कारकविभक्ति बलियसि इति नियमात् तत्र चतुर्थी बाध्यते। एवञ्च द्वितीया भवति तर्हि मुनित्रयम् इत्यत्र द्वितीया एव भवति, न तु चतुर्थी। समीचीनं। श्रीमध्ये प्रतिपादितं यत् मुनित्रयम् इत्यत्र द्वितीया विभक्तिः कारकविभक्तिः अस्ति। एवं च नमस्ते स्वाहा सुधालम्बषड्योगात् इत्यनेन प्राप्ता विभक्तिः उपपद्विभक्तिः अस्ति, चतुर्थी विभक्तिः। अतः अत्र उपपद्विभक्तेः कारकविभक्तिर्बलीयसि इति न्यायात् अत्र कारकविभक्तिः द्वितीया विभक्तिः एव भवति, न तु चतुर्थी विभक्तिः। यथा तत्र हरये नमः इति प्रयोगे तत्र चतुर्थी भवति, तद्वत् अत्र न भविष्यति, यतोहि अत्र उपपद्विभक्तेः कारकविभक्तिर्बलीयसि इति न्यायः।
इदानीं पुनः अत्र नमस्वस्ति स्वाहा तथा लम्बषड्योगाच्च इत्यस्यैव विषये जिज्ञासा क्रियते। यथा हरये नमः इत्यत्र चतुर्थी भवति। परन्तु अत्र मया पृच्छ्यते यद् महोदयैः यत् उक्तम् उपपदविभक्तेः कारकविभक्तिर्बलीयसी इति न्यायः अत्र स्वीकर्तव्यः। तर्हि लक्षणप्रमाणाभ्यां वस्तुसिद्धिः न हि कथनमात्रेण। अस्य न्यायस्य स्वीकारे किं मानं? वयम् इमं न्यायं नैव स्वीकुर्मः, तत्र मानं देयं। किं मानं, किमर्थम् अयं न्यायः स्वीकर्तव्यः इति मम प्रश्नः। महोदयेन पृष्टं यत् मुनित्रयं नमस्कृत्य इत्यत्र कार्यविभक्तित्वात् द्वितीया विभक्तिरेव जाता, यतोहि उपविभक्तेः कार्यविभक्तिर्मर्यादया। परं महोदयेन पृष्टं यत् अत्र किं मानं, यतोहि लक्षणप्रमाणाभ्यां वस्तुसिद्धिः न हि कथनमात्रेण। अत्र किं प्रमाणं येन कारकविभक्तेः बलीयस्त्वं स्वीक्रियते। तदा अस्माभिः उच्यते कारकविभक्तिर्या वर्तते सा अंतरंगा विभक्तिर्भवति। यतोहि सर्वापि उपविभक्तयः क्रियाकारकभावमूलकाः एव भवन्ति। सर्वेपि सम्बन्धाः क्रियाकारकभावमूलकाः भवन्ति। सर्वादौ क्रियाकारकभावसम्बन्धः एव भवति। तदनन्तरं कश्चन अपरः सम्बन्धः भवितुं शक्नोति। यथा राजपुरुषः इत्यत्र स्वस्वामिभावसम्बन्धः। यदि सर्वादौ राजा ददाति, पुरुषः स्वीकरोति, तर्हि तदा एव अस्माभिः निर्धार्यते यत् नाम राजपुरुषः इत्यत्र स्वस्वामिभावसम्बन्धः। यदि राजा स्वामी वर्तते, पुरुषः सेवकः वर्तते, अतः तदा एव अस्माभिः निर्धार्यते यत् अत्र स्वस्वामिभावसम्बन्धः। यदि राजा न दद्यात्, पुरुषः न स्वीकुर्यात्, तर्हि कथम् अत्र स्वस्वामिभावसम्बन्धः निर्धार्येत। अतः सर्वादौ क्रियाकारकभावसम्बन्धः एव भवति। अतः प्रथमोपस्थितत्वात् तस्य अन्तरङ्गत्वम्। अतः क्रियाकारकभावसम्बन्धप्रतिपादिका या कारकविभक्तिः तस्याः एव बलीयस्त्वम्। अतः उपविभक्तेः कारकविभक्तिर्बलीयसी इत्यत्र प्रथमोपस्थितत्वात् अन्तरङ्गत्वं कारकविभक्तिः। तस्मात् अस्मिन् न्यायस्वीकारे अन्तरङ्गत्वमेव मूलं वर्तते। मूलं वर्तते। अतः न्यायः स्वीक्रियते। तस्मात् अत्र कारकविभक्ति द्वितीया विभक्तिरेव भवति, चतुर्थी विभक्ति न भवति इति सिद्धान्तः। श्रीमद्भिः प्रतिपादितं यत् मुनित्रयम् इत्यत्र उपपदविभक्तेः कारकविभक्तिर्बलीयः इति न्यायस्य जागरूकत्वात् अत्र चतुर्थी विभक्ति न भवति। परन्तु नमः स्वस्ति स्वाहा सदा अलमसदयोगाच्च इति सूत्रं तु हरये कास्यां नमः इत्यत्रापि नमपदस्य सहोच्चारणे सति उसको ऐसे ठीक से थोड़ा नमः स्वस्ति स्वाहा कैसे थोड़ा बोलिए। इदानीं नमः स्वस्ति स्वाहा स्वधानं वसत्योगाच्च इति सूत्रस्य विषये किञ्चित् जिज्ञास्यते। यथा हरये नमः इत्यत्र चतुर्थी विभक्तिः भवति, यतोहि सूत्रार्थः नमस्पदस्य सहोच्चारणे सति। यतोहि सूत्रार्थः प्रदर्शितः भवति। क्या? हाँ, यतोहि भवद्भिः सूत्रार्थः प्रदर्शितः यत् नमस्पदस्य सहोच्चारणे सति चतुर्थी विभक्तिः भवति। उदाहरणं दत्तं हरये नमः इति। तर्हि यथा हरये नमः इत्यत्र चतुर्थी विभक्तिः भवति, तद्वदेव हरये काश्यां नमः इत्यत्रापि नमः इति पदस्य काश्याम् इत्यनेन सह सहोच्चारणमस्ति, योगः अस्ति। यथा हरि इत्यनेन सह वर्तते, यथा हरि इत्यनेन सह नमः इति पदस्य योगः अस्ति, यतः तत्र हरि इत्यत्र चतुर्थी सञ्जाता हरये नमः इति रूपं सिद्धं। तद्वदेव हरये काश्यां नमः इत्यत्रापि काश्याम् इत्यत्र कथं न चतुर्थी विभक्ति इति मदीया जिज्ञासा। ऐसे श्रीमद्भिः प्रतिपादितं यत् अनुद करके उत्तर दीजिए। और क्या? प्रतिपादितं यत् हरये काश्यां नमः इत्यत्र कथं काश्याम् इत्यत्र चतुर्थी विभक्ति न। तदा उच्यते मया अत्र नमः स्वस्ति स्वाहा सदा अलमसदयोगाच्च इति सूत्रस्यार्थः भिन्नः एव। प्राप्ति कथं वर्तते चतुर्थ्याः काशीपदे? नमपदस्य सहोच्चारणे सति सूत्रस्य को अर्थः? नमः स्वस्ति स्वाहा सदा नमस्य सूत्रस्य का अर्थः? नमः पदस्य सहोच्चारणे सति चतुर्थी विभक्ति भवति।
अत्रापि यथा हरिणा साकं हरिपदेन साकं नमः पदस्य सहोच्चारणम् अस्ति, तथैव काशीपदेन साकं नमः पदस्य सहोच्चारणमस्ति। तेन कारणेन काश्याम् इत्यत्र चतुर्थी प्राप्ता। कथम् इत्यत्र चतुर्थी न तदा का उच्यते, विभक्ति वर्तते? सप्तमी विभक्ति वर्तते। तदा उच्यते मया अत्र अस्य सूत्रस्य निष्कृष्टार्थः यथा नमपदप्रयोज्य या विषयता तन्निरूपिता या विषयता तादृशविषयता प्रयोजकपदात् चतुर्थी विभक्ति भवति। अत्र नमपदप्रयोज्य विषयता उद्देश्यता रूपाख्या विषयता विधेयताख्या रूपा विषयता तन्निरूपिता विषयता उद्देश्यताख्या ये बता दीजिए पूरा कि ये तो ही हरिम उद्देश्य नमस्कारो विधीयते। नमस्कारो विधीयते। अतः अत्र नमः पदप्रयोज्य विषयता विधेयताख्या विषयता एवं च तन्निरूपिता विषयता उद्देश्यताख्या विषयता केवलं तत्प्रयोजकं पदम तत्प्रयोजकं पदं केवलं हरिपदमेव अस्ति, न तु काशीपदं। तस्मात् काश्याम् इत्यत्र चतुर्थी विभक्ति न भवति। यदि काशीरपि भवति, यदि काशीरपि भवति, उद्देश्यता प्रयोजकं पदं भवति, काशीम् उद्देश्यापि यदि कोऽपि नमस्कारस्य विधानं करोति, क्या हाँ नमस्करोति चेत् तत्र अपि चतुर्थी विभक्ति भवत्येव। काश्यै नमः इति प्रयोगो भवति। इत्यत्र विधेयताख्या विषयता नास्ति, अतः चतुर्थी विभक्ति न भवति। अरे काश्याम् इत्यत्र कथं विधेयताख्या भविष्यति भोः? उद्देश्यताख्या रूपविषयता नास्ति, अतः अत्र चतुर्थी विभक्ति न भवति। हाँ तत्पद प्रयोज्यात् चतुर्थी तद अपराधिक पहले वही बोलना चाहिए था। नमः शब्दस्य यो अर्थः तदर्थवाचकात् प्रातिपदिकात् चतुर्थी विभक्ति भवति। श्रीमद्भिः उक्तमत्र नमस्ते स्वाहा स्वधा छोड़ना नहीं है कुछ भी सब एकदम। अर्थावर्तते नमः इत्यादिग्रन्थं पदप्रयोज्य या विषयता तन्निरूपित या विषयता तादृश विषयता प्रयोजकं यत् प्रातिपदिकं तस्मात् चतुर्थी विभक्ति भवति। तन्निरूपिता या निरूपिता या विषयता तदर्थवाचकात् प्रातिपदिकात् चतुर्थी विभक्ति भवति। तादृश विषयता प्रयोजकं यत् पदं तस्मात् चतुर्थी विभक्ति। श्री हरे नमः काश्याम् इत्यत्र काशीम् हरे काश्यां नमः इत्यत्र अत्र काशीम् उद्देश्य नमस्कारः विधीयते। तर्हि यत्र नमः पदप्रयोज्य या विषयता नमः पदस्य यो अर्थः नमस्काररूपार्थः तन्निरूपित या विषयता विधेयताख्या विषयता नमः पद प्रयोज्य या विषयता विधेयताख्या विषयता तन्निरूपित या विषयता तन्निरूपिता या विषयता उद्देश्यताख्या विषयता एवं च तादृश तन्निरूपिता विषयता उद्देश्यताख्या विषयता तत्प्रयोजकं यत् पदं हरि इति वर्तते न काशी इति। अतः तस्मात् अत्र चतुर्थी विभक्ति भवति। यदा काशीम् उद्देश्य चतुर्थी विभक्ति भवति यदा काशीम् उद्देश्य नमस्कारः विधीयते तदा काश्याम् इत्यत्रापि चतुर्थी विभक्ति भवति। उद्देश्यता प्रयोजकत्वस्य सत्त्वात् तत्रापि चतुर्थी विभक्ति भवत्येव। काश्यै नमः इति प्रयोगो दृश्यते एव लोके, किन्तु यदि काशी अधिकरणत्वेन काश्याः अधिकरणत्वेन विवक्षा भवति तदा तत्र चतुर्थी विभक्ति न भवति। तदा तु तत्र किं भवति? उद्देश्यतायाः तत्र सत्त्वात् असत्त्वात् तत्र इति श्रीमद्युक्तं तत्र उच्यते मया तु पूर्वं महोदयेन यत् अत्र मुनित्रयमित्यत्र उपविभक्तेः कारकभक्तिर्वदयसि इति न्यायस्य सञ्चारः कृत्वा अथ च द्वितीया विभक्तिः कृतः। एकः प्रयोगः अस्ति स्वयं हुवे नमस्कृत्य। यदा मुनित्रयं नमस्कृत्य इत्यत्र महोदयेन तत्र उपविभक्तेः कारकभक्तिर्वदयसि इति न्यायस्य सञ्चारः कृत्वा यदा मुनित्रय सञ्चारं कृत्वा यदा मुनित्रयमित्यस्य द्वितीया विभक्तिः कृता तद्वदेव स्वयं हुवे नमस्कृत इत्यत्रापि तस्य न्यायस्य सञ्चारं कृत्वा अत्रापि स्वयं हुवं नमस्कृत इति प्रयोगः स्यात्। तर्हि कथं तत्र उपविभक्ते कारकभक्तिर्वलीयस्य अस्य न्यायस्य प्रवृत्तिः कृता एवं तत्र यथा तथा च तत्र यथा चतुर्थी विभक्ति भवति तथैव अत्रापि स्वयं हुवे नमस्कृत हाँ नहीं स्वयं भुवे नमस्कृत इत्यत्र यथा चतुर्थी विभक्ति भवति तथैव मुनित्राय नमस्कृत इति मुनित्रयं नमस्कृते इत्यत्रापि चतुर्थी विभक्ति भवितव्या, किन्तु कथं न भवति? यथा स्वयं हुवे नमस्कृत इत्यपि चतुर्थी विभक्ति भवति
तथैव मुनित्रयं नमस्कृत्य इत्यत्रापि चतुर्थी भक्ति करणीया तर्हि कथम् अत्र चतुर्थी भक्ति न भवति इति निर्णयः। अत्र या चतुर्थी विभक्ति सा चतुर्थी विभक्ति भवद्भिः यदुक्तं यथा स्वयंभुवे नमस्कृत्य इत्यत्र चतुर्थी विहिता तथैव अत्र मुनित्रयम् इत्यत्रापि चतुर्थी स्यात् इति भवद्भिः पृष्टं। तदा उच्यते अत्र या चतुर्थी विभक्तिः स्वयंभुवे नमस्कृत्य इत्यत्र या चतुर्थी विभक्तिः सा चतुर्थी विभक्तिः अन्येन सूत्रेण क्रियते। तत्सूत्रं वर्तते उपमितं व्याघ्रादपि क्रियार्थोपपदस्य च कर्मणि क्रियार्थोपपदस्य च कर्मणि स्थानिनः नहीं क्रियार्थोपपदस्य च कर्मणि स्थानिनः। सीताराम गड़बड़ाए हुए हैं। सीताराम अभी नहीं देखा हूँ, आए नहीं देखा हूँ। काहे नहीं देखे यार, देखना चाहिए था। क्रियार्थोपपदस्य च कर्मणि स्थानिनः इत्यनेन इसमें समय ज़्यादा लगता है ना, अब देख के आते तो क्या हो जाता, क्या है कि नहीं? क्रियार्थोपपदस्य च कर्मणि स्थानिनः इत्यनेन सूत्रेण अत्र चतुर्थी विभक्ति भवति। है यार, जैसे ये देखें अतः क्रियार्थोपपदस्य च कर्मणि स्थानिनः इत्यस्य अर्थः वर्तते। क्या वर्तते? चलो भैया इतना समय नहीं है, हाँ जल्दी से पूरा करना, एक बार आगे बढ़ाना। श्रीमद्भिः सीताराम गड़बड़ाए हुए। मुनित्रयं नमस्कृत्य इत्यत्र चतुर्थी आसनकार्थं पुनश्च दोषान्तरं दीयते यत् स्वयंभुवे नमस्कृत्य इत्यत्र यथा चतुर्थी भवति तद्वदेव अत्रापि तां मुनित्रयं नमस्कृत्य इत्यादि चतुर्थी स्यात् कथं न चतुर्थी भवति इति श्रीमतां प्रश्नः। अत्र उच्यते मया यत् समेपि नाम समापि च द्वितीया विभक्ति अरे सर्वा बोल दो भैया। सर्वापि विभक्तयः उपपदविभक्तयः न सन्ति एवं च समापि विभक्तयः कार्यविभक्तयः न सन्ति। यथा नमस्ते ऐसा बोलो, सर्वा विभक्तयः कारक विभक्तयः अपि सन्ति उपद विभक्तयः अपि सन्ति। सर्वा सर्वा विभक्तयः नहीं सर्वा विभक्तयः कारकविभक्तयः अपि सन्ति। द्वितीयाद्याः सर्वाः अपि द्वितीयाद्याः सर्वाः अपि विभक्तयः कारकविभक्तयः सन्ति एवं च उपविभक्तयः अपि सन्ति। तर्हि अत्र या चतुर्थी विभक्ति स्वयंभुवे नमस्कृत्य तत्र या चतुर्थी विभक्ति सा कारकविभक्तिः वर्तते न उपविभक्तिः वर्तते। यतोहि नमस्ते सालम्बषड्योगात् इत्यनेन सूत्रेण अत्र चतुर्थी न वेता वर्तते अपितु क्रियार्थोपदस्य च कर्मणि स्थानिनः इत्यनेन सूत्रेण अत्र चतुर्थी वेता वर्तते। सा चतुर्थी कर्मणि भवति अतः कर्मत्वप्रतिपादकत्वात् तस्याः क्रियाकारकभावसम्बन्धप्रतिपादकत्वम् एवं च कार्यत्वं सिद्धम्। अतः सा चतुर्थी अपि कार्यवृत्तिः वर्तते। क्रियार्थोपदस्य च कर्मणि स्थानिनः इति सूत्रस्य कः अर्थः इति चेत् क्रियार्था क्रिया उपपदस्य तत् क्रियार्था क्रिया उपपदस्य तादेश तुम्नन्त तदादेः अप्रयुज्यमाने सति तस्य तुम्नन्त तदादेः प्रगत्युपस्थाप्य क्रियानिरूपितं अनुत्कर्मं कर्म कर्मत्व विशिष्ट तदर्थवाचकात् चतुर्थी भवति। अर्थ याद नहीं किया बंधु है। क्रियार्थोपदस्य च कर्मणि स्थानिनः इति सूत्रस्य अर्थः वर्तते। क्रियार्था क्रिया उपपदं यस्य तारिश तुमनन्त तदादेः अप्रयुज्यमाने सति तस्य तुमनन्त तदादि प्रगत्युपस्थाप्य क्रियानिरूपित कर्मत्व विशिष्ट क्रियानिरूपितानुक्त कर्मत्व विशिष्टार्थ प्रतिपादिक वाचकात् प्रातिपदिकात् चतुर्थी भवति। यथा फलेभ्यो याति इत्यत्र फलानि आहर्तुं याति इति अभिप्रायः वर्तते। नाम फलेभ्यो याति इत्यत्र क्रियार्था क्रिया वर्तते यानक्रिया एवं च क्रियार्था क्रिया उपपदं यस्य तस्य तुमनन्त तदादेः आहर्तुम् इति
तुमनन्ततदारे तस्य अप्रयोगः अपि वर्तते। अतः तस्य अप्रयुज्यमाने सति तस्य तुमनन्ततदादि प्रकृति आंगोत्तरपूर्वक री धातु तत्प्रकृति अनुक्तकर्मत्व विशिष्ट कृति उपस्थाप्य क्रिया आहरण रूप क्रिया तन्निरूपित अनुक्त कर्मत्व विशिष्ट अर्थ प्रतिपादक वाचकम यत् प्रातिपदिकम फलति प्रातिपदिकम तस्मात् चतुर्थी भवति तर्हि फलेभ्यो याति इति भवति। एवमेव अत्रापि किं भवति स्वयंभुवे नमस्कृत्य इत्यत्र स्वयंभुवम् अनुकूलयितुं नमस्कृत्य इति अर्थाभिप्रायेण अत्र क्रियार्थक्रिया वर्तते नमस्काररूपी क्रिया क्रियार्थक्रिया नमस्काररूपी क्रिया एवञ्च अत्र अनुकूलयितुमिति तुमनन्ततदादेः अप्रयोगः अपि वर्तते। तर्हि तस्य अप्रयुज्यमाने सति तस्य नाम अनुकूलयितुम् इति तुमनन्ततदादि प्रकृति अनुकूलिति तदुपस्थाप्य क्रिया अनुकूलरूपा क्रिया अनुकूलनरूपा क्रिया तत्क्रिया निरूपित अनुक्त कर्मत्व विशिष्ट अर्थ प्रतिपादवाचकं यत् प्रातिपदिकं स्वयंभू इति प्रातिपदिकं तस्मात् चतुर्थी कृत्वा स्वयंभुवे इति भवति। समन्वये नमस्कृत्य इति भवति। नाम अत्र या चतुर्थी विहिता वर्तते सा कर्मणि आगता नाम कारकयुक्तिः वर्तते। अतः अत्र उपयुक्तेः कारकयुक्तिः वलीयसी इति न्यायस्य विषयः एव नास्ति। अतः अत्र चतुर्थ्याः निषेधः न भवति। एवं चतुर्थीं कृत्वा स्वयंभुवे नमस्कृत्य इति भवति। यदि कदाचित् मुनित्रयं नमस्कृत्य इत्यत्रापि मुनित्रयं अनुकूलयितुं नमस्कृत्य इति अर्थः यदि आकाङ्क्षते चेत् तदा तत्रापि मुनित्रयाय नमस्कृत्य इति भवितुं शक्यते। परन्तु एषः अभिप्रायः नास्ति। अतः तत्र श्रीमतां दीक्षित महोदयानाम् एषः अभिप्रायः नास्ति। अतः तत्र चतुर्थी न भविता तत्र कर्मणि द्वितीया इत्यनेन द्वितीयाय कृत्वा मुनित्रयं नमस्कृत्य इति भवति। महोदयैः प्रतिपादितं यत् सर्वाः अपि विभक्तयः कार्यविभक्तयः भवन्ति सर्वाः अपि विभक्तयः च उपपदविभक्तयः भवन्ति इति रीत्या अपि लगा देना। अत्र स्वयंभुवे नमस्कृत्य इत्यत्र या चतुर्थी विभक्तिः अस्ति सा कार्यविभक्तिः अस्ति। तो हि तद् विधायकं शास्त्रमस्ति क्रियार्थोपपदस्य च कर्मणि स्थानिनः इति। एवं च अत्र अतः तत्र तेन चतुर्थी विभक्तिः भवति। परन्तु अत्र मुनित्रयम् इत्यत्र या द्वितीया इत्यत्र या चतुर्थी विभक्तिः प्राप्ता नमस्स्वस्ति स्वाहा सुधालम्बषड्योगाच्च इत्यनेन सा उपपदविभक्तिः अस्ति। अतः उपपदविभक्तिविषये तु उपपदविभक्तेः कार्यविभक्तिर्बलीयसी इति न्यायात् अत्र द्वितीया विभक्तिः सञ्जाता कार्यविभक्तिं चतुर्थीं विभक्तिं प्रबाध्य। परन्तु तत्र स्वयंभुवे नमस्कृत्य तत्र तु चतुर्थी विभक्तिः अपि कार्यविभक्तिः एव अस्ति। अतः तत्र कार्यविभक्तिः चतुर्थी विभक्तिः भवति। अतः स्वयंभुवे नमस्कृत्य इति सिद्ध्यति। एवं च यदि अत्रापि ग्रन्थकारस्य तादृशः आशयः अस्ति यदि मुनित्रयम् अनुकूलयितुं नमस्कृत्य इति अस्ति तेषाम् आशयः तर्हि अत्रापि चतुर्थी विभक्तिः भविष्यति तत्र काचित् क्षतिर्नास्ति इति। किन्तु तादृशः अभिप्रायः नास्ति। अत्र तादृशः अरे अभिप्रायः द्वितीया कृता वर्तते तेन ज्ञायते अत्र किमस्ति। तत्र तादृशः अभिप्रायः नास्ति। अत्र ग्रन्थकारस्य तादृशः अभिप्रायः नास्ति। अतः अत्र द्वितीया एव उपपदविभक्तेः कार्यविभक्तिर्बलीयसी इति न्यायात् अत्र द्वितीया एव सञ्जाता इति एभिः प्रतिपादितम्। इदानीम् अत्र मया उच्यते यद् अस्माभिः यत् समासे काचित् विलक्षणा शक्तिः भवति समुदाये काचित् विशिष्टा शक्तिः भवति। यथा अत्र नमस्कृत्य इत्यत्र समासः अस्ति। नमस्कृत्य इति समस्तं पदमस्ति। तर्हि नमस्कृत्य इति समस्तस्य पदस्यैव अर्थवत्वमस्ति। न तु पदार्थैकदेशस्य नमस् इत्यस्य अर्थवत्वैव नास्ति। अतः नमस् स्वस्ति स्वाहा सुधालम्बषड्योगाच्च यतोहि इत्यस्मिन् शास्त्रे कृष्णसर्पः उन्मत्तगङ्गम् इत्यादौ तथैव दृश्यते। यतोहि समुदायस्यैव तत्र अर्थवत्वं दिक्यते अवयवानां तत्र अर्थवत्वं न दृश्यते। जहस्वार्थः अजहस्वार्थः इति वृत्तिद्वयं समासे वर्तते। तर्हि यत्र जहस्वार्थः वृत्तिः स्वीक्रियते चेत् तत्र किं नास्ति अर्थवत्वं नास्ति। स्वाहा सुधालम्बषड्योगाच्च इत्यत्र तु अर्थवान् नमःशब्दः अपेक्षितः। अतः यत्र अर्थवतः नमःशब्दस्य योगः भवति तत्रैव योग विशिष्टरूपोपादानस्य सत्वात् तत्र नमः स्वस्ति स्वाहा इत्यत्र
विशिष्ट रूपोपादान से सत्वात् तत्र अर्थवत् ग्रहणे नानर्थकस्य इयं परिभाषा प्रवर्तते। अतः अर्थवत्व विशिष्टायाः नमः शब्दः तेनैव योगे चतुर्थी विभक्ति भवति। अत्र तु नमः शब्दः निरर्थकः, अर्थवत्व विशिष्टः नास्ति। समुदायस्य अस्ति, अतः नमस्पदयोगे अत्र चतुर्थ्याः विभक्तेः प्राप्तिरेव नास्ति। तर्हि चतुर्थी विभक्ति वारणाय यद् भवद्भिः सर्वं प्रपञ्चं कृतं तद् न कर्तव्यम्। अतः अत्र द्वितीया विभक्तिः निर्विवादसिद्धा अस्ति इति मदीया जिज्ञासा। श्रीमद्भिः जिज्ञासितं यत् मुनित्रयम् इत्यत्र भवद्भिः यत् उक्तं नमस्पदसंव्याहारे अत्र नमस्वस्ति आएंगे बाबा अखाड़ा में, इत्यनेन चतुर्थी विभक्ति प्राप्ता आएंगे अखाड़ा में। तस्याः प्राप्तिरेव नास्ति। यतोहि नमस्कृत्य इत्यत्र समासो वर्तते। बड़े हैं। समासे अस्माभिः काचन विलक्षणा शक्तिः स्वीक्रियते। समासे शक्ति द्वे शक्ति भवतः। एका शक्ति जहात्स्वार्था जात्स्वार्था अजात्स्वार्था च। जात्स्वार्था च अजात्स्वार्था। तर्हि अत्र नमस्कृत्य इत्यत्र अस्माभिः समासे अस्माभिः सर्वत्र जात्स्वार्था वृत्तिरेव स्वीक्रियते। तर्हि नमस्कृत्य इत्यत्र समुदायविशिष्टस्यैव अर्थवत्वं वर्तते। नमस् इत्यस्य नास्ति कश्चन अर्थः अथ च उदाहरण दे देना चाहिए एक दो ठो हैं जो बताएं, जानते ही हैं आप लोग। यथा कृष्ण सर्पः अथ च उन्मत्त गंगम। कृष्ण सर्पः उन्मत्त गंगम का लौकिक विग्रह नहीं होता है, अलौकिक विग्रह ही केवल होता है। तर्हि कृष्ण सर्पः इत्यत्र यदि अस्माभिः अवयवविशिष्टस्य अर्थवत्वं स्वीक्रियते चेत् कृष्ण विशिष्टः सर्पः इति भाति, परम् अत्र कृष्ण सर्पः नाम गौरसर्पः एवं प्रतीयते इति अर्थः आयाति। तथैव अत्रापि नमस्कृत्य इत्यत्र समुदायविशिष्टस्यैव अर्थवत्वं नमस् इत्यस्य नास्ति कश्चन अर्थः। तर्हि नमस्वस्ति स्वाहा स्वधा लम्बसड्योगाचित् तत्र नमः इत्यस्य विशिष्टरूपोपादानं वर्तते। अतः अर्थवत् ग्रहणेनानर्थकस्य ग्रहणमिति परिभाषायाः सञ्चारात् अत्र नमः इति अर्थवतः एव ग्रहणं क्रियते, न अनर्थकस्य। तर्हि नमस्कृत्य इत्यत्र नमः इति अनर्थकं कथं चतुर्थी विभक्ति भवति इति महोदयेन जिज्ञासितं। तदा अस्माभिः उच्यते यत् सर्वत्र जहात्स्वार्था वृत्ति अस्माभिः नैव स्वीक्रियते। यतोहि जहात्स्वार्थः तु तत्रैव रूढिर्यत्र विरोधिनी, यत्र समुदायार्थस्य अथ च अवयवार्थस्य विषमवादः। शिवाकांत इनसे सुनो, बोलते रहिए, इनसे सुन लो। यत्र अवयवार्थस्य अथ च समुदायार्थस्य विषमवादः भवति तत्रैव अस्माभिः जहात्स्वार्था वृत्तिः स्वीक्रियते। यत्र समुदायार्थस्य अथ च अवयवार्थस्य विषमवादः न भवति तत्र अस्माभिः अजात्स्वार्था वृत्तिरेव स्वीक्रियते। तर्हि यथा कृष्णसर्पः इत्यत्र समुदायार्थवयवार्थयोः विषमवादः, कृष्णसर्पः इत्यनेन अत्र अवयवार्थस्य यदि प्रतीतिः क्रियते चेत् कृष्णविशिष्टः सर्पः, अथ च समुदायार्थस्य जात्स्वार्थावृत्ति कुत्र भवति? कृष्णसर्पः इत्यर्थः। कुत्र नियमः अस्ति कश्चन? जहात्स्वार्थः तु तत्रैव रूढिर्यत्र विरोधिनी। तर्हि कृष्णसर्पः इत्यत्र जहात्स्वार्था वृत्तिः वर्तते, परं नमस्कृत्य इत्यत्र जहात्स्वार्था वृत्तिः नास्ति। अतः नमस् किमर्थं न स्वीक्रियते सर्वत्र? किमर्थं न स्वीक्रियते सर्वत्र जहात्स्वार्था वृत्तिः? जहात्स्वार्था वृत्तिः अस्माभिः सर्वत्र स्वीक्रियेत तर्हि महाबाहु इत्यस्य प्रयोगस्य अनापत्तिः स्यात्। यतोहि महान् बाहु, महान् चासो बाहु इति महाबाहु। अत्र यदि अस्माभिः जहात्स्वार्था वृत्तिः स्वीक्रियते तर्हि महत् इत्यस्य किमपि अर्थः एव नास्ति। तर्हि आन्महतः समानाधिकरणजातीययोः इत्यनेन आत्ममत्र कथं स्यात्? तर्हि महाबाहु यतोहि तत्रापि विशिष्टरूपोपादानं वर्तते। विशिष्टरूपोपादानं वर्तते। अतः अर्थवत् विशिष्ट महतः एव आत्मं भविष्यति। अर्थवत् विशिष्ट महता एव आत्मं भवति, न तु अनर्थकस्य। तर्हि महाबाहु इति प्रयोगस्य अनापत्तिः स्यात्। अतः सर्वत्र अस्माभिः जहात्स्वार्था वृत्तिः अपि स्वीकर्तुं नैव शक्यते। अतः नमस्कृत्य इत्यत्र अजहात्स्वार्था वृत्तिः वर्तते। अतः नमस् इत्यस्यापि अर्थः, कृत्य इत्यस्यापि अर्थः। अतः नमस्वस्ति स्वाहा स्वधा लम्बसड्योगाच् इत्यनेन चतुर्थी विभक्तिः तु प्राप्ता वर्तते एव, नास्ति काचन हानिः। अतः तद्वारणाय कृतं यत् प्रपञ्चं तत्तु आवश्यकमेव। जय महाराज। श्रीमद्भिः प्रतिपादितं यत् अत्र अजहात्स्वार्था वृत्तिः बहुत हो गए यार, कह रहे थे। अतः अत्र तीन चार दिन पढ़ा है, उसी में क्या हो गए? परंतु अत्र नमः पदार्थे नमस्कारार्थे अन्वयविवक्षायाम् ऐसा ही होना नमस्वस्ति शुरू हो जाए। इत्यनेन शास्त्रेण चतुर्थी विभक्ति प्राप्ता वर्तते। एवं च सति
नमः क्यों शुरू हो जाए तो कहना पड़ जाएगा यार, बंद करो भाई। कर्मणि द्वितीया इत्यादि द्वितीया विभक्ति भवति। अत्र विषयः भिन्न भिन्न वर्तते। यथा सुट् सर्वेषाम् इत्यत्र सुट्टितोः विषय ऐक्यं वर्तते, तस्मात् वाद्यवादकभावः स्यात्। अनुद्य भी करने आना चाहिए है। अनुद्य आप किए नहीं अच्छे से। हाँ तन्निवारणार्थं वाद्यवादकभावः स्यात्। अतः तत्र अपवादत्वात् सुटागमो भवति। अत्र तु चतुर्थी विभक्तेः विषयः भिन्नमस्ति, एवं च द्वितीया विभक्तेः विषयः भिन्नमस्ति। तस्मात् अत्र वाद्यवादकभावः एव न स्यात्। वाद्यवादकभावः एव न स्यात्। अत्र द्वितीया विभक्तेः विषयः नमः पदम् एव, एवं चतुर्थी विभक्तेः विषयः नमपदमेव, एवं च द्वितीया विभक्तेः विषयः नामसमव्यवहारिकधातुः। तथा च सति विषयभेदात् अत्र वाद्यवादकः न स्यात् इति तन्निवारणार्थं भवदविभक्तेः कारकविभक्तिर्वलीयसी इति न्यायस्य औचित्यमेव नास्ति इति मदीया जिज्ञासा। अत्र श्रीमद्भिरुक्तं यत् अत्र द्वितीया विभक्ति एवं च चतुर्थी विभक्ति उभयोः मध्ये वाद्यवादकभावः एव नास्ति। यतोहि वाद्यवादकयोः समान विषयकत्वनियमः। अत्र नमः शब्दस्य योगमाश्रित्य अत्र नमस्वस्ति स्वाहा सदा लं सद्योगाच्चनेन सूत्रेण चतुर्थी प्राप्ता। एवं च अत्र क्री धातुमाश्रित्य अत्र कर्मणि द्वितीयानेन सूत्रेण द्वितीया प्राप्ता। अतः नमः पूर्वक क्री धातुमाश्रित्य माने क्री धातु से फले अन्वय विवक्षायाम, इतना ही बोलो। ये मत फले अन्वय विवक्षायाम अत्र कर्मणि द्वितीयानेन। ये तो क्री धातोरेव अर्थः वर्तते। नमः तु द्योतकः वर्तते, क्या निपातः अस्ति अतः द्योतकः वर्तते। अतः अत्र वादिवादकभावः नास्ति। यथा सर्वेषाम् इत्यत्र सुट् एवं च नुट् इत्यस्य एकस्याम् अवस्थायाम् एव प्राप्तिः वर्तते। अतः तत्र वाद्यवादकभावः अस्ति। अतः तत्र ह्रस्वनद्यापनिति सूत्रं बाधित्वा नाम्ना तु कनेन सूत्रेण सुट् भवति। किन्तु तथा आम प्रत्ययं निमित्तीकृत्य उभयोः प्राप्तिः वर्तते। सुट् नुटोः उभयोः प्राप्तिः उभयोः प्राप्तिः वर्तते। सुट् नुटोः हैं, ऐसे बोल देना, सुट् नुटोः हैं। आम प्रत्ययम हाँ उभयोः प्राप्तिः वर्तते। अतः तत्र नुटं बाधित्वा सुट् भवति। किन्तु एवं प्रकारेण अत्र नास्ति। अतः अत्र वाद्यवादकभावः एव नास्ति द्वितीया चतुर्थी उभयोः मध्ये। तर्हि अत्र उपरिभक्ते कारकविभक्तिर्वलीयसी इति न्यायमास्ति। तत्र चतुर्थी हाँ माने चतुर्थ्याः वारणं यत् कृतं तत् न समीचीनं प्रतिभाति, तस्य संगतिः न प्रतीयते। तस्य संगतिः न प्रतीयते इति श्रीमद्भिरुक्तं। अच्छा तत्र उच्यते मया अत्र नियमः वर्तते यत् द्योतकवाचकयोः संविभ्याहारे उभयपदप्रयोज्या विषयता। द्योतकवाचक पद संविभ्याहारे नमस्ते द्योतकवाचक पद संविभ्याहारे नमस् द्योतक अरे निपात है, निपाता नाम द्योतकत्वम अस्ति, वाचकत्वम नास्ति। क्या इससे नहीं करोगे यार, निपात संज्ञा कौन करता है? आए? तो नहीं हो जाएगी। काहे? अरे राम, ये भी बताना पड़ेगा, बड़ी समस्या। आए? नहीं आता, नहीं आता। क्या? साक्षात प्रवृत्ति नीचा। क्या क्या होती है इसकी? गति संज्ञा होती है। और गति की क्या होती है? गति जो होता है वो क्या होता है? निपात होता है। बाहर भगवान जो गति होता है वो प्रागृस्वरान निपाता, प्रागृस्वरान उसका अधिकार जाता है, तो इन सब में जाता है। क्या गति संज्ञा होती अच्छा निपाता होगी, समझे कि नहीं? तो उस प्रागृस्वरान निपाता का क्या होता है? अधिकार जाता है, इसलिए क्या हो सब निपात होते हैं। ठीक है ना भैया? चलो भैया। नमः इति द्योतकं गति नमः इत्यस्य गतिसंज्ञा भवति। तदा निपातः वर्तते। यदा निपातानां द्योतकत्वं तस्मात् नमः इति द्योतकं वर्तते। एवं च क्री इति राजकं वर्तते। जो भी गति होते हैं सब निपात होते हैं। कई सूत्र हैं गति संज्ञा करते हैं। अतः उभयोः संविभ्याहारे उभयपदप्रयोज्या विषयता भवति। अतः अत्र नमः
नमस्पूर्वक क्रिय धातुमाश्रित एव चतुर्थी विभक्ति प्राप्ता वर्तते एवं च नमस्पूर्वक क्रिय धातुमाश्रित एव द्वितीया विभक्ति प्राप्ता वर्तते अतः समान विषयता वर्तते तस्मात् यत् चतुर्थी भक्तेः वारणा यत्र उपविभक्तेः कारक विभक्तिर्बलीयसी इति न्यायस्य यत्र प्रवृत्तिः कृता तत्समीचीनं वर्तते। इतने किए थे। श्रीमद्वी षष्ठी व्यक्ति श्रीमद्वी नमस्कृत्य श्रीमद्वी 2 मिनट। आज मैं लेट आ गया, वो थे कल से सत्यम आए हैं क्या? अस्तु बंधनों का अतिक्रमण करते हुए क्या? पुनश्च अत्र आशंक्यते यत् नमस्कृत्य इत्यत्र कृदन्तवृत्ति वर्तते, नमकृतवृत्ति वर्तते, अतः कृदन्ते योगे सति कर्तृकर्मणो इति सूत्रेण अत्र कर्मणि षष्ठी व्यक्ति प्राप्ता वर्तते मृत्युवृत्ति। यतोहि कृदन्तपदं वर्तते नमस्कृत्य इति तर्हि योगे सति कर्मणि षष्ठी भवति इत्यस्य सूत्रस्य अर्थः। अच्छा, इतने सूत्र का अर्थ है। कर्मणि कर्तरि षष्ठी व्यक्ति। हाँ, तर्हि सम्पूर्णं वक्तव्यं। किमर्थमर्धं वदति? कृतयोगे सति अनुक्ते कर्मणि कर्तरि च षष्ठी व्यक्ति भवति। अत्र नमस्कृत इति कृदन्तस्य तथैव कृदन्त तदादि सहोच्चारणे सति क्या? कृदन्त दाने सहोच्चारणे सति कर्मणि च षष्ठी व्यक्ति भवति। उसका अर्थ तो बताया था। चलिए फिर बोलिए। तर्हि अत्र कृदन्तदादेः योगः वर्तते न नमस्कृत्य इति कृदन्तदादेः योगः वर्तते। अतः अनुक्तं यत् कर्म तत् वाचकं यत् प्रातिपदिकं नाम मुनित्र इति प्रातः तस्मात् षष्ठी व्यक्ति प्राप्ता वर्तते। कथम् अनुक्तं? यतोहि अत्वा प्रत्ययेन भावः उक्तः वर्तते। अर्थात् जगतः कर्ता कै कृष्णस्य कृतिः। तर्हि जगतः कर्ता यथा अत्र जगत्पदे किं भवति? हाँ, तद्वदेव कर्मत्वात् किं भवति? अनुक्तकर्मणः सत्वात् अत्र यथा षष्ठी विभक्ति भवति जगतः कर्ता, तथैव यतोहि कर्ता इत्यत्र त्रिच् प्रत्ययः वर्तते, कर्तरि आगतः वर्तते, त्रिच् प्रत्ययः कृत् वर्तते, अतः कृदन्त तदादेः प्रयोगः वर्तते, सहोच्चारणं वर्तते। अतः तत्र यथा किं भवति? कर्मवाचकत्वात् जगत्पदात् किं भवति? षष्ठी विभक्ति भवति। तथैव अत्रापि यथा जगतः कर्ता इत्यत्र तिच् कर्ता इत्यस्य कृदन्तदादेः सहोच्चारणस्य दत्तात् जगत् इति प्रातिपदिकात् अनुक्तकर्मणः वाचकात् प्रातिपदिकात् षष्ठी व्यक्ति भवति। तद्वदेव अत्रापि नमस्कृत इति कृदन्तदादेः प्रयोगस्य सत्तात् सहोच्चारणस्य सत्तात् मुनित्रय इति कर्म अनुक्तकर्मवाचकात् प्रातिपदिकात् षष्ठी व्यक्ति प्राप्ता वर्तते। कथं न षष्ठी भवति इति मदीयः प्रश्नः। महोदयैः पृष्टं यत् नमस्कृत्य इत्यत्र भावे त्वप्रत्ययः, अतः प्रत्ययेन भावः उक्तः, कर्म अनुक्तं कर्ता च अनुक्तः। अतः अत्र एकं सूत्रमस्ति सूत्रमस्ति षष्ठीविधाने कर्तृकर्मणोः कृति। अस्य अर्थः कृतयोगे सति अनुक्ते कर्तरि अनुक्ते कर्मणि च षष्ठी विभक्तिः भवति। तर्हि मुनित्रये उठ रहा है धीरे अनुक्तं कर्म उठ रहा पक्ष लग रहा है अनुक्ते कर्मणि अत्र षष्ठी विभक्ति कर क्या हो यार, कुछ है कर क्या? तेषां प्रश्नः। आगे वाले से जगतः कर्ता इत्यत्र अनुक्ते कर्मणि षष्ठी विभक्ति जाता जगत्पदात्, तद्वदेव अत्रापि अनुक्ते कर्तरि नहीं, उसको लगाइए। इत्यत्र अनुक्ते कर्मणि मुनित्रयम् इत्यत्र कथं न षष्ठी विभक्तिः इति तेषाम् आशयः। तत्र आइए उच्यते 4 बजे आइए, 4:30 बजे चाय के बाद। षष्ठीनिषेधकं शास्त्रमस्ति न लोकाव्ययनिष्ठा क्लर्थक्रीडाम्। अनेन शास्त्रेण अत्र षष्ठीविभक्त्याः निषेधः क्रियते। अतः अत्र षष्ठीविभक्तिः न भवति, अपि तु द्वितीया विभक्तिः एव भवति। अतः मुनित्रयं नमस्कृत्य इति सिद्ध्यति। अतः अत्र षष्ठीविभक्ति। चतुर्थी में छोड़ दिया है, वो साहचर वाला थोड़ा सा था। क्या नमा? हाँ, कैसा लिया जाएगा वो थोड़ा सा तो स्वरादि गण पठित लिया जाएगा कि साक्षात वो साक्षात प्रवृत्ति में जो साक्षात आदिगण में है वो वाला लिया जाएगा क्या? तो स्वस्थ आदि लिया जाएगा, सहचर वाला उसको पक्ष को लेकर के। ठीक है, आज नहीं करो, बस बहुत हो गया।
1 आध 1.5 घंटा चल रहा है नहीं भाई ठीक बहुत अच्छा सीताराम जी थोड़ा ध्यान दे के आइए हाँ हम आशा करते हैं कल आप क्या करेंगे आप भी बोलेंगे ताबड़तोड़ क्या और भैया तो बोल भाई करेंगे खैर अच्छे से ठीक भैया ठीक और पंडित सुनाए कि नहीं सुनाए सुनाए शिवाकांत सही सही गलती नहीं निकाले